श्री संकष्टमोचन हनुमान स्तोत्रम्। सिन्दूरपूररुचिरो बलवीर्य सिन्धुर् बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषश्रीर् लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर् बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषश्रीर् लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः
श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु। जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः। सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम्। उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः। श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति। स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः। सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु। जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः। सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम्। उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः। श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः
रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः
सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहव प्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहव प्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः
श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं
श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहव प्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवर्तोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहव प्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती
काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम्
उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान्मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान्मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं
शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं सिन्दूरपूररुचिरो बलवीर्यसिन्धुर्बुद्धिप्रवाहनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीर्लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचमोप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि दयते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटाविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविधूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुभूतये नः सीतार्दिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारितोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं दमनं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोः स्तवनं नराणां दारिद्र्यदुःखदहनं विजयं विवादे कल्याणसाधनमङ्गलवारणं च दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमस्तकामः श्रीमारुतिं समनुचिन्त्य पठे सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं श्रीसङ्कष्टमोचन हनुमानस्तोत्रं श्रीहनुमतार्पणमस्तु। ॐ श्री हनुमते नमः।